नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आब्रह्मलोकादाशेषात् आलोकालोकपर्वतात् ये वसन्ति द्विजा देवाः तेभ्यो नित्यं नमो नमः। सर्पन्तु ते भूताः ये भूता भूमिसंस्थिताः ये भूता विघ्नकर्तारः ते नश्यन्तु शिवाज्ञया। उग्रभूतपिशाचाद्याः ये च वै भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्मसमारभे। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम्। ममोपात्ता समस्ता दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थं प्रातः संध्या गायत्री महामन्त्र जपं करिष्ये। प्रणवस्य ऋषिर्ब्रह्मा देवी गायत्री छन्दः परमात्मा देवता भूरादिसप्तव्याहृतीनाम् अत्रिभृगुकृत्स वसिष्ठ गौतम काश्यप आंगिरस ऋषयः गायत्री उष्णिक अनुष्टुप बृहति पंक्ति त्रिष्टुप जगत्यः छन्दांसि अग्नि वायु अर्क वागीश वरुण इंद्र विश्वे देवाः देवताः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्।